ତୁ ବ୍ୟବସ୍ଥା ମାନୁଛି, ହଉ ଜାଣେ। ଅସ୍ତିଦାୟ ସର୍ବାଦେ ସର୍ବଦେବଦାୟ ବ୍ରହ୍ମଣାଗ୍ନି ସର୍ବଦେବଦାୟ ସୋନଃ ସର୍ବାଦ ସଂକଳ୍ପ କାଳ ପୁଷ୍ପାଞ୍ଜଳିं ସମର୍ପୟାମି। ଆୟୁର୍ଦେହି ରସ ଦେହି ପ୍ରିୟं ଦେହି ତୁମେବ ଚ ପୁତ୍ର ପୌତ୍ର ପ୍ରବଦନ୍ତ ଦେହି ମେ ଗଣନାୟକ ଯସ୍ୟ। ଡାହାଣ ହାତରେ ଦେ। ମେଘାଚିହ୍ନ ସାଗର ନିମ୍ନଗା ଯା ବସ ସେଠି, ଯା ଜଲ୍ଦି। ସୁଖ ସାଗର ସପ୍ତ ବିଭାଜନେ ସର୍ବତୀର୍ଥାନି ଚିନ୍ତୟିତ୍ୱା ପ୍ରବୋଧନ କଳ ଶସ୍ୟ ମୁଖେ ରୁଦ୍ର କଣ୍ଠେ କୃଷ୍ଣ ଭଗଦ୍ଦାଧୁस्तैव ମହାମଧ୍ୟମାତ୍ମନା ସ୍ମୃତା ମୁଖ ସାଗର ସପ୍ତ ବିପାଜମେଦନେ ଉଦରେ ସର୍ବଦେବତାନେ ଚିନ୍ତୟିତ୍ୱା ପ୍ରବୋଧୟତେ ଘଟସ୍ଥାନସ୍ଥ ଶିରୋହବୟମାରମ୍ଭାୟ ଗଣପତେ ନମଃ। ଗଣପତେ ମାବାହ୍ୟାମି। ଗଣପତେ ଅତ୍ରାଗଛ ବୃଣସ ସ୍ତମ୍ଭନମସି ବୃଣାୟ ବୃଣୋତ୍ରାଗଛ ଆଦିତ୍ୟାଦି ନବଗ୍ରଭ୍यो ନମଃ। ଆକୃଷେନ ସାବୃତମା ନିବେଶୟନ ମୂର୍ତ୍ତିମत्यନ୍ତేନ ହେନମନ ସवितार्थेन देवयाते भुवनानि पश्यनादित्यादि नवग्रभ्यो आदित्यादि नवग्रभ्योऽत्रागछ क्रक्रारविन्दकमहिता हवे सूरविन्दमघवानम् चन्द्रं धाताग्नि इन्द्राग्नि दशदिगपालभ्यो नमः। दिगपालमावाह्यामि। दिगपालभ्योऽत्रागछ ग्रामदेवते नमः। तारेश्वरि नमस्तभ्यरूप सख्यप्रदायन सारकाम प्रपेतति सदा मङ्गलकारिणि ग्रामदेवते नमः। ग्रामदेवते आवाहन संस्थापन समुध्यान सनिरोधन इन्द्राय नमाय नमः। वायुपे कुबेरसाराय नमः। यजमान सपत्नीक पुण्डरीक भवेति च सुमन पुष्पाञ्जलि समकृत्वा प्रत्वरे कालकण्ठिका मम विघ्न मम कर सर्वादि सर्वदैवताय तस्य ममानि स्थितामेघा सिन्धुसागरम् विश्वादिविश्वदैवताय पञ्चदेव नमस्तुते। अर्चिताभ्य सर्वदेवानां अर्चिताय कलशभ्य ॐ एकदन्तकमहाकाय कपीलगजकर्णकलम्बोदर विकटास विघ्ननाश विनायक धूमकेतुगणाधाख्यो हाले चन्द्रगजाननुद्वादेशे तानि नामानि च पठे शृणुयामि रवे वेदारम्भे विद्याहम्बे सङ्ग्रामे विकटेश्वर विघ्न तस्य जायते सर्वकार्येषु सर्वदा कुन्दोदराय हिताय स्मनार्चिताय ब्रह्मणाय अर्चिताय स्वाहा। ॐ प्राणाय स्वाहा, ज्ञानाय स्वाहा, ज्ञानाय समानाय स्वाहा। कुन्दोदराय समृदाय सर्वमङ्गलमाङ्गल्य शिव सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमस्तुते। शरणागतदिनार्थ परित्राणपरायणे सर्वसार्य हरे देवे नारायणे नमस्तुते। कलशस्य पुत्राय विभ्रान्तिचन्द्रस्य यजमानस्य सर्वरिष्टग्रहगणनार्थपूर्वक काठुर्याबाला आस्थानपतिबृहत्तरणे रुद्रनारायणे अम्बिके भास्करे तथा पञ्चदेवताभ्यो आसन् नमः। पञ्चदेवताभ्यो तारासुन पञ्चदेवताभ्यो तादयोताभ्यो नमः। क्षीरसभ्यं स्वाहा। पञ्चामृतेन शुद्धोदकेन स्नापयामि। अर्चनं पुष्पं समार्जन पुष्पं भक्तिपुष्पं समार्जनः। गणेश भास्कर विष्णु शिव दुर्गा तथैव च भिन्ना भिन्न न कर्तव्य। पञ्चदेव नमस्तुते। अर्चिताय पञ्चदेवताभ्यो नमः। पञ्चदेवतमावाह्यामि। पञ्चदेवताभ्यो अत्रागच्छ पञ्चदेवताभ्यो मम पूजा गृहाण पञ्चदेवताभ्यो आसनादिपादासनदाभ्यो अर्घ्यगन्ध पुष्पधूपदीपो आसन नमः। तादासन नमः। पादयो पाद्यं नमः। श्रीरसं स्वाहं नमः। पुष्पं नमः। धूपं नमः। दीपां नमः। धूपदीपासनवेद्यं संस्कृत्यः धूपतीजपुले देवान मनोहरमाघ्रेण सर्वदेवानां धूपं स्वाहा। गणे रुद्र नारायण धूपाथ प्रतिपूजितं धूपाथ प्रतिपूजितः। ଆଳୁ ଧୂପାଧ୍ୟପତି ପୂଜିतं ଦୀପାଧ୍ୟପତି ପୂଜିतं ସର୍ବଭୂତାଧ୍ୟପତିतं स्वाहा। अगणाय सर्वदेवानां अगुणोगणपरिक्रमाणि सर्वदेवताभ्यो मनसाय यज्ञं कृतेन सर्वदेवताभ्यो नारायणाय अमृतविधानमसे श्रद्धा। କ'ଣ? ଅମଣିଆ ବାଡ଼ି। କହିଲି ଜୁହାର ହବ, ମାଗିକିରି ମୁଣ୍ଡ ଲଗେଇକି ଜୁହାର ହେଲା। ଏକାଥରେ 6ଟା ଲାଇନ୍। 5ଟା ପକେଇବୁ ନା 6ଟା କାଇଁ? 6ଟା ପତ୍ର ହେଲା, 5ଟା କେମିତି? 5ଟା ପତ୍ର ଲାଇନ୍ 5ଟା ଆଳୁ। ପକେଇଦେ। କଳସ ଗଛ ଦେବି। ନା। ଟିକେ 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 ଟିକେ, ହଁ। କାଳେ କ'ଣ ଦେଇଥିବେ ସବୁ ଭୋଗ ରାଗ କି ନହେଲେ ଭଲ ମନ୍ଦ, କିଏ କ'ଣ ପୁରୀ ଭୋଗ କିଏ ଗୋଟେ ଯାଇଥିଲା କି? ଯିଏ ଖୋଜିବ ସେ ନେବ। ପାଣି ବୁଲେଇବି। ହାତ ଧରୁନି। ରହିଯିବା। ରହବ, କାହିଁ ବୁଲେଇକି ନା। ଦେ ସିଧି ହୁଲୁ ହୁଲି ପକେଇ ଦେ। ଦଉନ ମୁଣ୍ଡ ଲଗେଇ ତଳେ ଜୁଆର ହବୁ, ତତେ କହିଲି। ସର୍ବଦେବତାୟ ବ୍ରହ୍ମଣାୟ ସୁମନୋର୍ଚିତଭ୍ୟଃ। ଅର୍ଚିତାୟ ବ୍ରହ୍ମଣାଗ୍ନି ସର୍ବଂ ଗଣେଶାୟ ଗଣନାତ୍वा ଗଣପତି ହବାମହେ ନିଗଣାତ୍वा ଗଣପତି ହବାୟ ସୋମः ଗଣେଶ ଭଟାରକ ନୈବେଦ୍ୟं ସ୍ୱାହା। ଗଣେଶ ଭଟାରକ ନୈବେଦ୍ୟं ସ୍ୱାହା। ॐ त्र्यम्बकं यजामहे सुगन्धे पृथिवर्धनानमृतमृध्यमामृतागमहारुद्राय शिवभटारकाय नमः। शिवभटारक सम्भृतनैवेद्यं स्वाहा। भास्कराय दवादसमसङ्गाधकस्य भास्कराय केशमृतनैवेद्य स्वाहा। ॐ नारायणाय सुमन्दरविष्णु ब्रह्मसदापछन्देश्वर्यदेवोधुरा सत्यनारायणाय स्वाहा। ॐ तिष्ठा भयमे समुपस्थित सज्जम होम दुर्गे अस्मनम्बिका भटारकाय समृत नैवेद्यं स्वाहा। नमस्कार गणे रुद्रे नारायण अम्बिके। सत्यनारायणाय ददमान सर्वरिष्टग्रहकण्डन हे महाप्रभु पुष्पाणि सर्वदेवताय गृहाण पुष्पाञ्जलि वसिजा। ॐ खरपं सुलतनुगजेन्द्रवदनं लम्बोदरं सुन्दरं पश्यान्तमधुगन्धमधुपं व्याघ्रस्थलं जन्ताघातविदारिता गिरिवरे सुन्दरे सुवाकरे वन्दे गणेश भट्टारक तपोतनारविन्दे पुष्पाञ्जलि समर्पयामि। वन्दे देव उमा पशुपते सुरगुरु वन्दे जगतकारण वन्दे पन्नकभूषणमुखाधरं वन्दे पशुनापति वन्दे सूर्य शशाङ्कवह्निनयना वन्दे मुकुन्द प्रिय वन्दे भक्तजनाश्रयवरदं च वन्दे शिवशङ्कराय रुद्रभटारकाय तपतनारविन्दे पुष्पाञ्जलि समर्पयामि। जन्मण्डलं दीप्तिकार विशाल धृतरत्नपितृदारिद्र्यदुःखकयकारणन्तं पुनान्तो ततानि सर्वदेवताय सूर्यभटारकाय समृत तपतनारविन्दे पुष्पाञ्जलि समर्पयामि। शान्ताकारं भुजगशयनं এদিকে, এদিকে, এদিকে। ଏଇଠି ନମାଇ ପଡ଼ିଲ, ନମାଇ ପଡ଼ିଲ ଟିକେ। ଠାକୁର ପା ନମାଇ, ହଁ। ଆଉଟି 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 ଆଉଟି, ହଁ। ମୁଁ ହେଇ ମୁଁ, ହଁ, ନମାଇ ପଡ଼ିଲ, ହଁ। ସେଠି ମୁଣ୍ଡ ମାରିଦେ, ମୁଣ୍ଡ ମାରି, ହଁ। ହେଇ ଯା ଯା, ଟିକେ ଦେଇ ପଳା। ନମସ୍କାର ମନ୍ତ୍ରତନ୍ତ୍ରଂ ନ ଜାନାମି ନ ଜାନାମି ଦେବାର୍ଚनं वाम भक्त्या केवल हि गृहाण परमेश्वरं मम पुत्रादि सर्वकल्याणसहितब्रह्मणाविदपारगात्मधामिनिहया नमकरम समाधिना सहस्रवर्षान् दीर्घाभिपरमायमस्तु नारायण सतं भवतु। यज्ञाय सर्वदेहिना वासुदेव सदा मङ्गलकारक आयुर्देहि दुर्गां विद्यां देहि सरस्वती धनं देहि लक्ष्मी ब्रह्मणा सर्वदैवताय नारायण सुप्रसन्न भवन्तु। आयन्तु सर्वदेवानां ब्रह्मणाय आयुर्देहि दुर्गा विद्या देहि सरस्वती। ତୁ ପଳିଆ, ତୁ I, ତୁ ସେଇଠି ଯା। ବାପା କତିକି ଆଉ ଗୋଟେ ଛୁଆ ଅଛି। ଯା, ବାପା କତିକି। ବ୍ରହ୍ମଣାଗ୍ନି ସର୍ବଂ ବିଭାନ ବ୍ରହ୍ମଣା ସ୍ୱସ୍ତି ଦେବତାୟ ବ୍ରହ୍ମଣା ସ୍ୱସ୍ତିନା ବ୍ରହ୍ମଣାୟ ଅର୍ଚିତାୟ ସହସ୍ରବର୍ଷାଣ ଦୀର୍ଘଦିପୁରମାୟ ବିଷ୍ଣୁପୁଣ୍ୟାହं ବିଦ୍ୟାପୂଜନପକମस्तु ମୁच्ୟତାରାज्य प्रदान सन्तिर्भवतु कलशस्य विक्रमचन्द्रनाम ध्वजस्य ददमानस्य सर्वस्य सर्वधामस्य सर्वदैवताभ्यो स्मन् स्वस्थान गच्छ। नमस्कार कर, गच्छ गच्छ। श्रेष्ठ प्रवाह स्वस्थान गच्छ। पञ्चदेवताभ्यो स्वस्थान गच्छ। कलशपूजित देवताभ्यो स्वस्थान गच्छ। गच्छान् सर्वदेवताभ्यो ब्रह्मणाय ସେଟା କ'ଣ ଗଳେଇଥିବୁ ଏଇ ତୁ କଣ ଆଇଲୁ? ଲୋଡ଼ି ଫୋଡ଼ି ପକେଇ। ପଳେଇବନି କ'ଣ ଆଉ? କୁଶ ତମକୁ ଦବ ନା କ'ଣ? ଅଛି ତ। ଗରମ କରିବ। ତୁ ଆଗେ ମୋ ପୁଅର କାମ ସରିଲା କି? ହଁ। ନା, ମୁଁ ଗଲି ଏଠୁ। ଯା ପଳା। ବଇଥା ଚା ଆଣିବି। କଣ ଦେବି? ପିନ୍ଧିବ ତାକୁ ତମ ହାତକୁ ପିନ୍ଧିବ। ଆଉ ସେ ନାଇଁ, ସେ ହବ ନାହିଁ, ଦାଦା ହାତକୁ ସୂତା। ସୂତା ଗୁଡ଼େଇକି ଲଗେଇବ, ତମ ହାତକୁ ହବ ଲଗେଇବ। କ'ଣଟେ? ଓହୋ, ର, ହର୍ଷିତା ବଡ଼ ହେଇଯାଉ, କେତେ ଗୋଟେ ମୁଦି ଘିତି ଆସିବା। ଆଣ୍ଟି ଦେ, ପଡ଼ିବ ପଡ଼ିବ। ବାବୁ ବାବୁ, ତୁ ଆଗ ମୁଦି ଦେଇକି I. Harshita ବଡ଼ ହେଇଯାଉ, ଆଣିବା ଆଉ। କରିବ ଚେନ୍ ମୁଦି ଦବ ଲଗେଇବ। ନା, ହର୍ଷିତା ମା, ହର୍ଷିତା ମା ରାଜି ହେଇଯିବା, ଦେଖିବା। ମୁଁ। ନା ନା, ସଇଲା। ପାନ କି ଖାଉଛି?